स्वस्तिनः पूषा विश्ववेदाः स्वस्तिनस्तार्क्ष्यो अरिष्ठनियमिः स्वस्ति नो बृहस्पतिर्दधातु हों शान्तिस्शान्तिशान्तिः मूषिकवाहन मोदकहस्ता चामरकर्णविलम्बितसूत्रं वामनरूपमहेश्वरपुत्रविघ्नविनायकपादनमस्ते गजाननं भूतगणादिसेवितं कपित्तजम्बूफलसारभक्षितम् मासुतम शोक विनाश कारणं नमामि विघ्नेश्वर पाद पंकजम् ॐ लम गणपतये प्रचक्षं तत्वमसि त्वमेव तो केवलं कर्तासि त्वमेव तो केवलं धर्तासि त्वमेव तो सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं तो वच्मि सत्यं वच्मि अवत्तम वाम अवक्तारं अवस्त्रोतारं अवधातारं अबाधातारं अवानूतारं अवसिष्यं अपुरास्तात् अवत्तरात्तात् धरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्पं छिन्मयः त्वमानन्दमयस्पं ब्रह्ममयः त्वं सच्चिदानन्दादिते योऽसि प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयो असि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्ततिष्ठतिः सर्वं जगदिदं तयि प्रथ्येति तं भूमिरा पोनलो निभा चत्वारि वाक्पदानितं गुणत्रयातीतह देहत्रयातीतह कालत्रयातीत अवस्थात्रयातीतं तं भोला धारे स्थितो असनित्यं शक्तित्रयात्मकत्वं योगिनो ध्यायन्तु नित्यं तं ब्रह्मश्वं विष्णुत्वं वग्निश्वं वायुश्वं सूर्यश्वं चन्द्रमाश्वं ब्रह्मभूर्भवश्वबरो गण आदि एन पूर्वोच्चार्य अनुस्वारः परतर अर्धेन्दुलसितं तारेण रुद्धम् अकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहितासन्धिः सन्धिः सैषा गाणि सिविद्या गणगरुषिः विचृद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदंताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते चतुर्हस्तं नैवे एकदं चतुर्हस्तं पासमङ्कुशधारिणं रदं च वरदं भस्तै बिभ्राणं रक्तं लम्बोदरं सोर्पकर्णकं रक्तवासनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः पूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं सृष्ट्यादो प्रकृते परम् एवं ध्यायति यो नित्यं संयोगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः येदर्वशीर्ष्यम योधीते स ब्रह्म भूयाय कल्पते सर्व विघ्रैन्न बाध्यते सर्व सुख में दाप्यते सायमधीयानों दिवस पापं नाशयतिधीयानों रात्रि सायं प्रातः प्रयुंजानो अपोर्वीयानो भवति धर्मार्धकाममोक्षं च विन्दति इदमधर्वशीर्ष्यमशिष्याय न देयं यो यदि मोहादास्यति स पापी भवति सहस्रावर्तनात् यं यं काममधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति सवाग्नी भवति